माँ सरस्वती अष्टोत्तर शत नामावली। माँ सरस्वती के 108 नाम। ॐ सरस्वत्यै नमः। ॐ महाभद्रायै नमः। ॐ महामायायै नमः। ॐ वरप्रदायै नमः। ॐ श्रीप्रदायै नमः। ॐ पद्मनिलयायै नमः। ॐ पद्माक्षयै नमः। ॐ पद्मवक्त्रायै नमः। ॐ शिवानुजायै नमः। ॐ पुस्तकभृते नमः। ॐ ज्ञानमुद्रायै नमः। ॐ रमायै नमः। ॐ परायै नमः। ॐ कामरूपायै नमः। ॐ महाविद्यायै नमः। ॐ महापातकनाशिन्यै नमः। ॐ महाश्रयायै नमः। ॐ मालिन्यै नमः। ॐ महाभोगायै नमः। ॐ महाभुजायै नमः। ॐ महाभागायै नमः। ॐ महोत्साहायै नमः। ॐ दिव्याङ्गायै नमः। ॐ सुरवन्दितायै नमः। ॐ महाकाल्यै नमः। ॐ महापाशायै नमः। ॐ महाकारायै नमः। ॐ महाङ्कुशायै नमः। ॐ पीतायै नमः। ॐ विमलायै नमः। ॐ विश्वायै नमः। ॐ विद्युन्मालायै नमः। ॐ वैष्णव्यै नमः। ॐ चन्द्रिकायै नमः। ॐ चन्द्रवदनायै नमः। ॐ चन्द्रलेखाविभूषितायै नमः। ॐ सावित्र्यै नमः। ॐ सुरसायै नमः। ॐ देव्यै नमः। ॐ दिव्यालङ्कारभूषितायै नमः। ॐ वाग्देव्यै नमः। ॐ वसुधायै नमः। ॐ तीव्रायै नमः। ॐ महाभद्रायै नमः। ॐ महाबलायै नमः। ॐ भोगदायै नमः। ॐ भारत्यै नमः। ॐ भामायै नमः। ॐ गोविन्दायै नमः। ॐ गोमत्यै नमः। ॐ शिवायै नमः। ॐ जटिलायै नमः। ॐ विन्ध्यवासायै नमः। ॐ विन्ध्याचलविराजितायै नमः। ॐ चण्डिकायै नमः। ॐ वैष्णव्यै नमः। ॐ ब्राह्मय्यै नमः। ॐ ब्रह्मज्ञानैकसाधनायै नमः। ॐ सौदामिन्यै नमः। ॐ सुधामूर्त्यै नमः। ॐ सुभद्रायै नमः। ॐ सुरपूजितायै नमः। ॐ सुवासिन्यै नमः। ॐ सुनासायै नमः। ॐ विनिद्रायै नमः। ॐ पद्मलोचनायै नमः। ॐ विद्यारूपायै नमः। ॐ विशालाक्ष्यै नमः। ॐ ब्रह्मजायायै नमः। ॐ महाफलायै नमः। ॐ त्रयीमूर्त्यै नमः। ॐ त्रिकालज्ञायै नमः। ॐ त्रिगुणायै नमः। ॐ शास्त्ररूपिण्यै नमः। ॐ शुम्भासुरप्रमिथिन्यै नमः। ॐ शुभदायै नमः। ॐ स्वरात्मिकायै नमः। ॐ रक्तबीजनिहन्त्रे नमः। ॐ चामुण्डायै नमः। ॐ अम्बिकायै नमः। ॐ मुण्डकाय प्रहरणायै नमः। ॐ धूम्रलोचनमर्दनायै नमः। ॐ सर्वदेवस्तुतायै नमः। ॐ सौम्यायै नमः। ॐ सुरासुरनमस्कृतायै नमः। ॐ कालरात्रयै नमः। ॐ कलाधारायै नमः। ॐ रूपसौभाग्यदायिन्यै नमः। ॐ वाग्देव्यै नमः। ॐ वरारोहायै नमः। ॐ वाराह्यै नमः। ॐ वारीजासनायै नमः। ॐ चित्राम्बरायै नमः। ॐ चित्रगन्धायै नमः। ॐ चित्रमाल्यविभूषितायै नमः। ॐ कान्तायै नमः। ॐ कामप्रदायै नमः। ॐ वन्द्यायै नमः। ॐ विद्याधरसुपूजितायै नमः। ॐ श्वेतानन्नायै नमः। ॐ नीलभुजायै नमः। ॐ चतुर्वर्गफलप्रदायै नमः। ॐ चतुराननसाम्राज्यायै नमः। ॐ रक्तमध्यायै नमः। ॐ निरञ्जनायै नमः। ॐ हंसासनायै नमः। ॐ नीलजङ्घायै नमः। ॐ ब्रह्मविष्णुशिवान्मिकायै नमः। ॐ सरस्वत्यै नमः।